सूर्याष्टकम्। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वरतमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं। लोहितं रथमारूढं सर्वलोकापितामहं महापापाहरं देवं तं सूर्यं प्रणमाम्यहं। त्रैगुण्यं च महाशूरं ब्रह्म विष्णु महेश्वरं महापापाहरं देवं तं सूर्यं प्रणमाम्यहं। बृंहीतं तेजसां पुञ्जं वायुराकाशमेव च प्रभुस्त्वं सर्वलोकानां तं सूर्यं प्रणमाम्यहं। बन्दूकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्राधरं देवं तं सूर्यं प्रणमाम्यहं। विश्वेशं विश्वकर्तारं महातेजप्रदीपनं महापापाहरं देवं तं सूर्यं प्रणमाम्यहं। श्रीविष्णुं जगतां नादं ज्ञानविज्ञानमोक्षदं महापापाहरं देवं तं सूर्यं प्रणमाम्यहं। सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। अमिषं मधुपानुञ्चयः करोति रविर्दिने सप्तजन्मा भवेद्रोगी जन्म जन्म दरिद्रता। स्त्रीतैला मधुमांसानि ये त्यजन्ति रविर्दिने नव्याधिशोकदारिद्र्यं सूर्यलोकं सागच्छति। లైక్ కొట్టండి, దగ్గరి వాళ్ళందరికీ షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ ఐకాన్ని నొక్కండి.